इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। अत्र सर्वेषु नामसु ब्रह्मशब्दः अनुवृत्तः वर्तते। अयं च शब्दः ब्रीहि वृद्धौ इति धातोः मनिन् प्रत्यये कृते उत्पन्नः शब्दः। तथा च तस्य अवयवार्थो भवति निरतिशयबृहत्ववत् यस्मिन् वस्तुनि निरतिशयं बृहत्वं वर्तते तद् ब्रह्म। तथा च त्रिविधपरिच्छेदशून्यं ब्रह्मतत्त्वमेव ब्रह्मशब्देन उच्यते इति वेदान्तशास्त्ररीत्या वर्तते। परन्तु अवयवार्थः एवम् अस्ति चेदपि तस्य अनेके रूढार्थाः भवन्ति। तपः उच्यते, वेदाः उच्यन्ते, विप्राः ब्राह्मणाः उच्यन्ते, ज्ञानम् उच्यते। एते सर्वेपि तस्याः अर्थाः तस्य शब्दस्य अर्थाः भवन्ति। तेभ्यः हितः इत्यर्थे ब्रह्मण्यः इति शब्दो भवति यत्प्रत्ययं कृत्वा। एवञ्च ब्रह्मणे हितः ब्रह्मण्यः इति एवम् अर्थो लभ्यते। तस्य हितं ददाति यः हितकरः भवति सः भगवान् ब्रह्मण्यः इति शब्देन स्तूयते। ब्रह्मण्याय नमः इति। ब्रह्मकृत् इति द्वितीयं नाम। तत्र ब्रह्म करोति इति ब्रह्मकृत्। कृञ् धातोः क्विप् प्रत्ययः। ब्रह्म करोति इत्युक्ते वेदं करोति इत्यर्थं स्वीकुर्मः। वेदस्य वक्ता कल्पादौ वेदस्य वक्ता इत्यर्थे भगवान् ब्रह्मकृत् इति स्तूयते। अथवा ज्ञानं करोति इत्यर्थो भवतु। यः कोऽपि अर्थः स्वीकर्तुं शक्यते। ब्रह्मकृते नमः। तदनन्तरं ब्रह्मा इति पुल्लिङ्गशब्दः। ब्रह्मा इति पुल्लिङ्गशब्देन प्रजापतिः चतुर्मुखः उच्यते। स तु सृष्टिकर्ता भवति इति प्रसिद्धं पुराणेषु। साक्षात् भगवानेव तद्रूपम् आपन्नः सन् सृष्टिकर्ता इति वेदितव्यम् इति ब्रह्मणः प्रजापतेः स्वरूप आरोपं कृत्वा भगवान् स्तूयते ब्रह्मा इति। ब्रह्मणे नमः। अनन्तरं ब्रह्म इति नपुंसकलिङ्गशब्दः। तत्रापि ब्रह्मणे नमः इत्येव चतुर्थी। परन्तु नपुंसकलिङ्गेन ब्रह्मशब्देन निर्गुणं ब्रह्मतत्त्वम् उच्यते। तदपि भगवतः वास्तविकं वस्तुगत्या तदेव वास्तविकं स्वरूपम् इत्यभिप्रायेण भगवान् स्तूयते ब्रह्मणे नमः इति। ब्रह्मविवर्धनः इति तदनन्तरं नाम। ब्रह्मणो विवर्धनः ब्रह्मविवर्धनः इति षष्ठी समासः वक्तव्यः। ब्रह्मशब्देन तपः ग्रहीतुं शक्यते, ज्ञानं ग्रहीतुं शक्यते इति। तस्य विवर्धकः अयं पोषकः भगवान् इत्यभिप्रायेण भगवान् स्तूयते ब्रह्मविवर्धनः इति। वि उपसर्गपूर्वक वृद्धधातोः ल्युप् प्रत्यये विवर्धनः इति शब्दो भवति। ब्रह्मणः विवर्धनः ब्रह्मविवर्धनः तपसः पोषकः इत्यर्थः। ब्रह्मविवर्धनाय नमः इति चतुर्थ्यां प्रयोक्तव्यम्। अनन्तरं ब्रह्मवित् इति शब्दः। ब्रह्मवेत्ति इति ब्रह्मवित् इत्युक्ते परमात्मतत्त्वं वेत्ति इति वा वेदं वेत्ति इति वा यत्किमपि अर्थः स्वीकर्तुं शक्यते। ब्रह्मवेत्ति इति विदधातोः क्विबन्तशब्दः अयं भवति। ब्रह्मवित् इति। ब्रह्मविदे नमः। ब्राह्मणः इति एतदनन्तरं शब्दः। तत्र सामान्यतः विप्रः इत्यर्थे ब्राह्मणः इति शब्दो भवति। अथवा ब्रह्मज्ञानी इत्यर्थे ब्रह्मभावं प्राप्तः इत्यर्थेपि ब्राह्मणशब्दः वर्तते। उभयथापि तत्स्वरूपं भगवतः आरोप्य ब्राह्मणशब्दः भगवति प्रयोक्तुं शक्यते। ब्रह्मणः अयम् इति ब्राह्मणः। तस्य अयम् इति अण्प्रत्ययः। अयम् अण्प्रत्ययान्तशब्दः ब्राह्मणः इति। तस्येदम् इत्यण्प्रत्ययः। ब्राह्मणाय नमः। अनन्तरं ब्रह्मी
इत्यस्ति। ब्रह्म अस्य अस्ति इति ब्रह्मी इति तपोवान् इत्यर्थे मतुबर्थः भवति। अत्रापि इनि प्रत्ययः कथञ्चित् सम्पादनीयः। ब्रह्मी इति ब्रह्मिणे नमः इति चतुर्थ्यां प्रयोक्तव्यम्। ब्रह्मज्ञः इति तदनन्तरं तत्रापि ब्रह्म जानाति इति ब्रह्मविद् इत्यस्य योऽर्थः स एव ब्रह्मज्ञः इत्यस्यापि अर्थः। तर्हि कश्चित् अर्थभेदः पौनरुक्त्यवारणाय अस्माभिः सम्पादनीयः। सामान्यतो जानाति विशेषतो जानाति इत्यर्थभेदः कल्पयितुं शक्यते। अथवा तत्र वेदं जानाति इति एकत्र, अन्यत्र परमात्मस्वरूपं जानाति इति अन्यत्र इत्येवं यया कयाचित् रीत्या अर्थभेदं प्रकल्प्य पौनरुक्त्यं वारयितुं शक्नुमः। ब्रह्मज्ञाय नमः। ब्राह्मणप्रियः इति अन्तिमं नाम। ये ब्राह्मणाः पूर्वोक्तशब्देन ग्रहीतुं शक्याः तेषां प्रियः प्रीतिकरः इति ब्राह्मणप्रियः इति शब्दः। प्रीङ् धातोः कप्रत्यये प्रियः इति भवति। ब्राह्मणानां प्रियः ब्राह्मणप्रियः। ब्राह्मणप्रियाय नमः।